सभायै नमः। वैदिकं मातृकाविज्ञानम् इत्यंशम् अधिकृत्य किञ्चित् वक्तुमिच्छामि। भारतः अयम् आर्षभूमिः, कर्मभूमिः, धर्मभूमिः इति सङ्कीर्त्यते। ईदृशे अस्मिन् देशे विविधाः संस्कृतयः सम्प्रदायाश्च सनातनाः विराजन्ते। तेषाम् आधारभूतस्य वैदिकवाङ्मयस्य प्रचाराय परिरक्षणाय च ग्रन्थरूपेण निर्माय प्राचीनाः निक्षिप्तवन्तः। ग्रन्थानाम् आरचनं तस्मिन् काले मातृकासु कृतं दृश्यते। तासु मातृकासु संस्कृतभाषायां वैज्ञानिक सांस्कृतिक कला आरोग्य गणित आगम धर्मशास्त्र वेदान्तादि विषयाः उपलभ्यन्ते। एते विषयाः भारतीयसंस्कृतेः आधारभूताः इत्युक्तौ नास्ति सन्देहः। अतः ताः मातृकाः अपि संस्कृतिरक्षणे अत्यन्तं पात्रतां वहन्ति इति ज्ञायते। विषयरक्षणैकशीलाः प्राचीनाः स्वविषयप्रस्तुतिम् अनादृत्य ग्रन्थरचनां कृतवन्तः इत्यतः तेषां ग्रन्थानां लेखने इतिहासः नोपलभ्यते। ऐतिहासिककाले ये मातृकाः लब्धाः तासां निर्णयश्च कर्तुं कालनिर्णयः कालनिर्णयश्च कर्तुं अशक्यम् अध्यवसितम्। एवञ्च केषाञ्चन ग्रन्थानां सर्वात्मना उपलब्धिरपि कष्टसाध्यम् आपतितम्। अतः ऐतिहासिककाले विद्वांसः मातृकाग्रन्थेषु यत् निक्षिप्तं विज्ञानं तस्य रक्षार्थं प्रतिलिपिकरणं कर्तुम् उद्युक्ताः सन्तः। विविधेषु पत्रेषु प्रतिलिपिकरणं शारदा ब्राह्मी इत्यादिभिः लिप्यन्तरीकरणं च कृतवन्तः। तत्तत्प्रदेशस्य शैत्य वातातपादि स्थितिभ्यः तेषां पत्राणां भेदनिरूपणं तेषां संरक्षणाय अनुसर्तव्यानां नियमानाम् अवलोकनं च अस्य व्यासस्य मुख्यविषयः। आधुनिककाले यन्त्रसहायेन ग्रन्थानां प्रतिलिपिकरणं कुर्वन्ति, किन्तु सनातनकाले ईदृशः अवकाशः नासीत्। अतः हस्तलेखनद्वारा प्रतिलिपिकरणम् अकुर्वन्, किन्तु प्रतिलिपिप्रक्रियायां आदर्शप्रति अपेक्षया केचन दोषाः प्रतिलिपिसञ्जाताः इति तेषां परिशीलनेन ज्ञायते। प्रतिनिधिकरणार्थम् उपयुक्ताः मातृकाः बहुप्रकाराः श्रूयन्ते। यथा भूर्जौ वा तेजपत्रौ वा तथा वा तालपत्रकौ विना गुरुश्च दैवेशी पुस्तके कारयेत् प्रिये संभवे स्वरपत्रे च ताम्रपत्रे च शङ्करी अन्यवृक्षत्वचि देवी कखा केतकी पत्रके मृत्ताम्रपत्रारौत्य वा बटपत्रवरानने अन्यपत्रे वा सुदृढे निलेखयः लभ्यसे इति एतानि च वचनानि योगिनीतन्त्रग्रन्थे उपलभ्यन्ते। एतदनुसृत्य लेखनार्थम् उपयुक्ताः मातृकाः तालपत्रं, भोज्यपत्रं, कार्पसपटः, काष्ठफलकं, लोहपत्रं, शिलाफलकं, मृत्तिकाफलकं, कागजपत्रं इत्यादिरूपेण अष्टविधानि इति ज्ञायते। इदं पत्रं ताडपत्रमिति द्विधा व्यवह्रियते। पुनरिदं श्रीतालं तालपत्रं, भोज्यपत्रं, कर्पसपटः, काष्ठफलकं, लोहपत्रं, शिलाफलकं, मातृकाफलकं, मृत्तिकाफलकं, कागजपत्रं एवं रूपेण बहूनि
उपयुक्तानि सन्ति। कागजपत्रम् एतेषां विनियोगः 105 AD काले मोघल चक्रवर्तिना परिपाल्यते चीनादेशात् स्वीकृत्य प्रारब्धमासीत्। टी साई इति नामका पंडिताः अस्य परिचयं कृतवन्तः। इदं च पत्रं काकलीपत्रम् इति नामान्तरे व्यवह्रियते। धर्माभ्युदय इति जैनग्रन्थः जैनभाण्डागारे निक्षिप्ता अस्ति। नन्दिनागरी लिप्यां लिखितं भागवतपुराणे ब्रिटिश् पुरातनवस्तु प्रदर्शनशालायाम् अस्ति। अनन्तरं A4 सेंटीमीटर परिमाणे विद्यमाने भगवद्गीता मातृका तंजावूरु प्रान्ते सरस्वती महल मध्ये अस्ति। एते सर्वे कागजपत्रेषु उपलभ्यन्ते। एवमेव अभिज्ञानशाकुन्तलनाटके नलिनीपत्रस्य प्रस्तावना दृश्यते। नैषधीचरिते केतकीपत्रस्य प्रस्तावना विद्यते। एवञ्च एताः मातृकाः शिवलिङ्गरुद्राक्ष खड्गचक्रादि आकृतिषु उपलभ्यन्ते च। एतादृशानां संस्कृति संरक्षणे पात्रतां वहन्तीनां मातृकाणां संरक्षणं तद्गत विषयपरिशीलनं तेषाम् आधुनिकविज्ञानसहायेन प्रकाशनादिकं च कर्तव्यं। तद्वारा तेषां पूर्वाचार्याणां परिश्रमः सार्थको भवति इति उक्त्वा विरम्यते। धन्यवादः।